అప్పుడు కాదు రామాయ రామభద్రాయ రామచంద్రాయ వేదసే రఘునాథాయ सीतायापतये नमः। भोक्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्त आनुकूल्यताफलसिद्धिरस्तु। शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं धन्वदनं ध्यायेत् सर्वविघ्नोपशान्तये। देवलग्नं सृजनं तदेव नारायणं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते देङ्घ्रिकमस्मरामि। यत्र योगीश्वर कृष्ण यत्र पार्थो धनुर्धरः श्रीविद्योद्भोतद्रवामी धर्मधर्ममा सकल कल्याण भाजनं यत्प्रजायते पुरुषस्तमजन् नित्यं प्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति देशाभिमङ्गलम् येषां बुद्धिस्तो भगवान् मङ्गलायतनं हरिः आवस्तेषां येस्तेषां पुस्तेषां पराभवः येषां देवरस्यामो हृदयस्तोदनार्दनः आपदामपहट्टारन्दादारं सर्वसुखदाम् लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् वन्दामहे महेशान छन्दकोदण्डकन्दनं जानकीहृदयानन्दं चन्दनं रघुनन्दनं यस्य तद्वक्त्राद्याः पारिषद्याः परश्यतं विघ्नं विघ्नं भरतं विश्वक्षेणन्तमाश्रये श्रोतस्मात्तारकं कर्मनिखिलं येन सूत्रितं तस्मै समस्तवेदार्थविदे गुणसे नमः। सूत्राणामन्य गुप्तानां नेत्रं यच्छस्तरीकृतं सूत्रं वैखान संबंधे भगवत्कर्मसूचकं नारायण पिता यस्य माता जाति हरिप्रिया भृग्वादिमनय शिष्या तस्मै श्री विघ्नसे नमः। श्री लक्ष्मी नारायणाभ्यां नमः। श्रीमते विघ्नसे नमः। रघुमरीत्यत्रिकस्य वेभ्यो नमः। ओम नमः सुतसे नमः सुतहस्मदये नमः सखीना पुरोगानान्यक्षुरे नमो दिवे नमः पृथिव्ये सप्रथमाम्मे गोपाया एषभ्यास भासतः तानिन्द्रियावतः पुरो सर्वमायुपासदां सर्वेभ्यः श्रीमहाभागवतजनेभ्यो नमः। भगवतो अभिरेणा भगवतो अवीर्येणा भगवतस्तेजसा भगवतः कर्मणा भगवदानुगृहीतो भगवदानुध्यातो भगवध्यात्वा भगवत्कर्म करिष्यामि तद्भगवानुमन्यता अपक्रामन्तभूतानि विधाता प्रेतविद्युताः एजाकरवन्ते देवता भूतंस्थितम् अपसत्वन्तो ये भूता भूतंस्थिताः ये भूता विघ्नकर्तारः श्रीगच्छन्त्वा क्रियाहरे आसनं तस्य दिव्याः मेरावृष्टर्हि तुलच्छन्दः श्रीकूर्मो देवता आसने योगः भयानि तालोका देवी त्वं विष्णुना कृता यज्ञधारे मान्देवी पवित्रं कुर्जासनं शैलविद आधारमनन्तं कौर्मरूपिणम् आसनस्य विशुद्ध्यर्थम् आत्मानन्दं वदे हरिं नमस्कारः। अमनन्दासनाय नमः। योगासनाय नमः। विमलासनाय नमः। कूर्मासनाय नमः। भूसुद्धिं कृत्वा अस्तोमेते भूपारकाः एतेषामविरोधेन ब्रह्मकर्म समारभेत्। गणवस्य वरब्रह्मर्षि देवी गायत्री छन्दः परमात्मा देवता प्राणायामे योगः ओम सत्यं वन्दसर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् भोजो देवसंकृतं ब्रह्म ऊर्ध्वमस्य वरो साभ्यां शुभे शोभयाभ्यर्य मुहूर्ते श्री गोविंद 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 श्री महाविष्णुराज्ञेय नवत्तमानस्याद्य ब्रह्मणः द्वितीयवराध्ये श्वेतवराहकल्पे दैवश्वतमन्वन्तरे कलियुगे प्रथमकाले द्वितीयवर्षे कृष्णाकावेर्योर्मध्यदेशे भगवदालये भगवद्भागवत आचार्याणां सन्निधौ अस्मिन् वर्तमानेन व्यावहारिकचान्द्रमानेन प्रभवादिशक्तिसंवत्सराणां मध्ये अस्ति श्री अराभवनाम संवत्सरे उत्तरायणे वसन्तर्तो वैशाखमासे शुक्लपक्षे सौतिम्यायां शुभदितो वासरः वासरस्तु सोमवासरयुक्तायां रोहिणी नक्षत्रयुक्तायां तदुपरि मृगशिरा नक्षत्रयुक्तायां शुभनक्षत्र शुभयोगशुभकरणमुहूर्त एवं वरुणेयुक्तायां अस्यां शुभदितो अस्य देवदेवस्य श्रीमद्ग्रान्तकोटिब्रह्माण्डनायकस्य कल्याणगुणाकरस्य अवात्मनमस्तगामस्य निखिल जगदुत्तरसंहारकारकस्य सर्वसिद्धेः सर्वनियामकस्य श्रीभूलीलाकरकमलसंवाक्यमाना
शरण नदि नैवलस्य श्री वैखाल सत्सं शिवानंदविदं युहात्मकस्य साधु जन प्रार्थना सार्थकीकरण शरण वैभवोद्भासितस्य सेव्यमान अमृतन हृदयारविन्दा निवासर्जकस्य श्री मंगलाद्रि क्षेत्र निवासिनः श्री राज्यलक्ष्मी समेत लक्ष्मी नृसिंहस्वामिनः अनुग्रह प्रसादित्यर्थं श्रीमानस्य जनकुल गोत्रोद्भवस्य और कल्याण उत्तराषाढ़ा नक्षत्र जातायाः मकर राशौ जातस्य और कल्याण नामधेयस्य संपूर्ण आयुष्याभिवृद्ध्यर्थं देहे सर्वग्रह दोष निवारण योग्यता प्रसिद्ध्यर्थं स्वामिनः अनुग्रह प्रसादेन शीघ्रमेव मनस्संकल्पितकार्यत्यर्थं मनोवाञ्छा प्रसिद्ध्यर्थं सर्वग्रह दोष निवारण योग्यता प्रसिद्ध्यर्थं श्रीवान् अश्वत्रोद्भवस्य चिरंजीवी नामधेयस्य राधा नाम्याः जानकीनाग नामधेयस्य शिरीषा नाम्याः वेदांत रामक्षर नामधेयस्य रवीन्द्रनाथ नामधेयस्य शिवकुमारी नाम्याः वेदमार्ष गोत्रोद्भवस्य सुमन नामधेयस्य हरिप्रियंका नाम्याः सहस्रा नाम्याः सितारा नाम्याः मार्कण्डेय गोत्रोद्भवस्य सूर्यकुमार नामधेयस्य गौरी अनुषा नाम्याः यमानस्य हंजाबा बाबारावृत्यर्थं प्रियंका हंजाबा बाबारावृत्यर्थं रवीन्द्र हंजाबा बाबारावृत्यर्थं सहकुटुम्बानां क्षेम धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काम्य मोक्ष चतुर्विध पुरुषार्थ फल सिद्ध्यर्थं मम जातकरीत्या जन्म नक्षत्र जन्म राशि जन्म लग्न दशातु नाम नक्षत्र नाम राशि नाम लग्न दशातु ये ग्रहाः अरिष्ट स्थानेषु स्थिताः येषां शुभग्रहाणां शुभफल योग्यता सिद्ध्यर्थं दृष्टिदोष परदोष शत्रुदोष निवारण सिद्ध्यर्थं स्वामिनः अनुग्रह प्रसादेन शीघ्रमेव मनस्संकल्पित कार्याणाम् आनुकूल्यता सिद्ध्यर्थं अस्मिन् ग्रामे राष्ट्रे सर्व संपत् समृद्धि योग्यता सिद्ध्यर्थं पाणिपन्थ पशु समृद्धि योग्यता सिद्ध्यर्थं लोक कल्याणार्थं स्वामिनः अनुग्रह प्रसादेन षट्चक्र महासुदर्शन नारसिंह नवग्रह विशेष धन्वन्तरि अनुग्रह प्रसादेन संपूर्ण आरोग्य सिद्ध्यर्थं विशेष मूलमंत्र लं हम यं रं वं सूत्रपतिजासहित श्री विश्वक्षेणाय नमः। पुष्पेण आसनं परिकल्पयामि एष्यामदिशोपदानामनाधर्यामे सत्ताञ्जलितां ददातु। सूत्रपतिजासहित श्री विश्वक्षेणाय नमः। प्रणामं समर्पयामि प्रार्थनां समर्पयामि। आग्नेय यस्मात् प्रजामहे ता विश्वे सदात्ममहितोऽनुशुम्भो ऐराजन्तेषु तन्निधत्तां। सूत्रपतिजासहित श्री विश्वक्षेणाय नमः। शुद्धोदकेन स्नापयामि, रोतेन विमृजामि। ओं विं ओं सुं वं जं
अप्सरस्यो गन्धो गन्धर्वेषु चेत्यसः दैवो यो मानुषो गन्धः समागन्धस्वरभिर्जुषत सूत्रपदीजयासेत श्रीविश्वक्षेणाय नमः दिव्यश्रीचन्दनं समर्पयामि तत्सद्गुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ विश्वक्षेणाय नमः ॐ शान्ताय नमः ॐ हराय नमः ॐ अमिताय नमः ॐ नित्यानवायने नमः ॐ सूत्रवत्यै नमः ॐ जयायै नमः सूत्रवती जयासेत श्रीविश्वक्षेणाय नमः नानाविधपरिमलपत्रपुष्पपूजान् समर्पयामि अग्निन्दोतं वृणीमहे होतारं विश्ववेदसं अस्य यज्ञस्य सुकृतं सूत्रवती जयासेत श्रीविश्वक्षेणाय नमः परिमलधूपमाग्रापयामि दीपं दर्शयामि धूपदीपानन्तरम् अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्वामिनः अर्चना कैङ्कर्य साफलयत्यर्थं सर्वशान्त्यर्थं गुरोपहारं निवेदयामि ॐ नमो नारायणाय नमो भगवते वासुदेवाय स्वामिने नमः गुरोपचु ॐ नमो नारायणाय नमो भगवते वासुदेवाय नमो विष्णवे नमः गुरोपहारं निवेदयामि पानीं समर्पयामि आचमनीयं समर्पयामि ताम्बूलं पूगीफलैश्च कर्पूरेर्नागवल्लीतलैरिदं मुक्ताचूर्णसमायुक्तं ताम्बूलं प्रतिगुह्यतां ताम्बूलं समर्पयामि अथ कर्पूरनीराजनं दर्शयामि ॐ सम्भ्राजं च विराजं चाभिष्टैर्याजनो गृहे लक्ष्मीराष्ट्रस्य या मुखे तयामासकुं सृजामसि स्वामिने नमः कर्पूरनीराजनं दर्शयामि ओम श्रीयकान्ताय कल्याणनिधये श्रीवेङ्कटनिवासाय श्रीनिवासाय मंगल नीराजनं दर्शयामि नीराजनानन्तरं शुद्धा आचमनीयं समर्पयामि नमस्करोमि गोविन्द गोविन्द ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద లక్ష్మీ నృసింహ గోవింద గోవింద सर्वोपचारान् समर्पयामि अनया ध्यानावाहनादि त्रयोदशोपचार पूजा भगवान् सर्वात्मकः सूत्रपतिजया सहित श्री विश्वक्षेणः सुप्रसन्नः सुप्रीतो वरदो भवतु उत्तरे शुभकर्मण्य विघ्नमस्तु विश्वक्षेणस्य प्रसादं देवस्य पादुकयोर्निक्षिपे यजमानस्य शिरसा गृह्णामि शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति गणमालीकदेशाङ्गे शङ्के चक्रे च नन्दके श्रीमान् नारायण विष्णुर्वासुदेवोऽभिरक्षतु शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति ॐ श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने स्वक्षेणस्य परिपूर्णानुग्रहः प्रसादसिद्धिरस्तु यजमानस्य मनस्सङ्कल्पितकार्यसिद्धिरस्तु येन यज्ञमयजन्तदेवास्तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानस्य जन्तेऽत्र पूर्वे साध्याः सन्ति देवाः विश्वक्षेणमिदास्तानं प्रतिष्ठापयामि शोभनार्थं क्षेमाय पुनः आगमनाय च ॐ तारासु सप्तसु च मानशेषु सरत्सरित्सु परिपूरितेषु अपोमि गह्नं प्रतिपादयिष्ये गृह्णामि सत्तागुं सुचरगुं सुशर्मा इदमाप शिवा शिवतमा शान्ता शान्ततमा शुभा शुभतमा भूता भूततमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृता अमृतरसाः भूता ब्रह्म पवित्रेण भूता सूर्यस्य रश्मिभिः सर्वतीर्थजलं पुण्यं पावनं सर्वकारणं विष्णुपादोद्भवं शुद्धं सर्वमङ्गलदायिना ब्रह्मणा संवृतं गच्छा मन्त्रभूतं सुभावहं कावेरी तुङ्गभद्रा च कृष्णवेणी च गौतमी भागीरथीति विख्याता पञ्चगङ्गा प्रकीर्तिताः पूज्याग्रराक्षदान् छिन्दे एतत्कर्म विघातिनः तामर्पयामि कुम्भेऽस्मिन् साफल्यं कुरु कर्मसु अक्षराजसमुद्भूता शाखाया पल्लवध्वजः अस्मान् कुम्भे हर्पयामि सर्वदोषापनुत्तये नारिकेलसमुद्भूता त्रिनेत्रहरसिंहदा जगयाविरतं सर्वं पापं पीडाञ्च वेदुरा अहिरत्नानि दाशुते सुवानि सैतावगः भागं चित्रमीमहे पुष्पगन्धतुलस्य क्षतानि विन्यस्य करगे पाञ्चभूतिकमावाहयामि
जले सर्वतीर्थजलमावाहयामि ओम एते शतं वरुणये सहस्रं यज्ञाः पाशाविदता पुरुत्र येभ्यो न इन्द्रः सवितोतविष्टुर्विश्वे देवा अमुञ्चन्तु मरुतस्वस्या ओम वरुणमावाहयामि चेत्समावाहयामि मुक्ताम्बरधरमावाहयामि यादस्पतिमावाहयामि गंगादि सर्वतीर्थजलाय वरुणाय नमः पुष्पेण आसनं परिकल्पयामि वरुणाय नमः आसनं परिकल्पयामि आद्यं समर्पयामि गंगादि सर्वतीर्थजलाय वरुणाय नमः अर्घ्यं समर्पयामि आचमनीयं समर्पयामि औपचारिकस्नानं समर्पयामि रोतवस्तोत्तर्याभरणार्थं पुष्पाणि समर्पयामि ओम वरुणाय नमः ओम प्रचेतसाय नमः ओम रक्तांबरधराय नमः ओम यादस्पतये नमः गंगादि सर्वतीर्थजलाय वरुणाय नमः नानाविध परिमल पत्रपुष्पपूजान् समर्पयामि परिमल धूपमाग्रापयामि मे धूपाश्रुभिनो दिव्यधूपादिवासिताः धूता ब्रह्मपवित्रेण धूता सूर्यस्य रश्मिभिः परिमल धूपमाग्रापयामि ज्योतिष्य देवानां तेजस्य प्रभः भास्करो महातेजा दीपोऽयं प्रतिगुह्यतां दीपं नमस्कार दीपं दर्शयामि धूपदीपानन्तरम् अर्घ्यं समर्पयामि आचमनीयं समर्पयामि अर्चना कैङ्कर्य साफलयत्यर्थं सर्वशान्त्यर्थं बहुबीजबलान् निवेदयामि ओं नमो नारायणाय ओं नमो नारायणाय भगवते वासुदेवाय ओं नमो विष्णवे नमः पानीं समर्पयामि आचमनीयं समर्पयामि पयामि अथ कर्पूरनीराजनं दर्शयामि ओम सम्राजं च विराजं च भिष्टयाजना गृहे लक्ष्मी राष्ट्रस्य यामुखेतय आसगुं सृजामसि विराजनं दर्शयामि ओम सम्राजं च विराजं च भिष्टयाजना गृहे लक्ष्मी राष्ट्रस्य यामुखेतय आसगुं सृजामसि वानेन महावरुणाय नमः नीराजनं दर्शयामि नीराजनानन्तरं आचमनीयं समर्पयामि नमस्करोमि गोविन्द गोविन्द सर्वोपचारान् समर्पयामि ओम भवद्भिर्ज्ञातः पुण्यं पुण्याहं वाचयिष्ये आच्युतां पुण्याहं करोमि पुरुष्टा स्वस्तितः प्रोक्षितम् अस्तु प्रजापतिप्रियतां प्रियतां प्रजापतिः शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्त्वा एतयः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्त्वा एतयः शुभानि वर्धन्तां वर्धन्तां शुभानि ओम मतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे दिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधान तदे पदं समोढवस्य वागुंसुरे श्रीणिपदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् कृष्णाः कर्माणि वस्यते यतो अवृतानि वस्पशे इन्द्रस्य यज्ञः सखा तद्विष्णोः परमं पदगुं सदा पश्यन्ति सूरयः दिवेव चक्षुरा ततं तद्विप्रासो पञ्चभोजाग्रवागुं तस्समिन्धते विष्णोर्यत्परमं पदं प्रविणोदात् प्रविणसत्तरस्य प्रविणोदात् सनरस्य प्रियं सदो प्रविणोदा वीरवते मिषन्नो प्रविणोदारा आसते दीर्घमायुः सविता पश्चाता सविता पुरस्ता सवितोदरात्ता सविता धरात्ता आदो सविता न सवित सर्वदा आदिं सविता नो रासतां दीर्घमायुः नवो नवो भवति जायमानोऽह्नाङ्के तर्षसामेत्यग्रे भागं देवेभ्यो विददात्याजं प्रजन्त्रमास्तरति दीर्घमायुः विद्युन्नयापदं तेदविद्योर्भरं ते मे अप्याकाम्यानि जनिष्ठो अवोनर्यस्या आदप्रोर्वसी स्थिरत दीर्घमायुः शतञ्चे एव शरदो वर्धमानस्य तं हेमन्त शतमुपसन्तान् शतमिन्द्राग्ने सविता बृहस्पतिस्य तायुषा अभिषेमं पुनर्दुः अष्टो देवा वसवः सौम्यासश्चतस्रो देवीर्जनाः श्रविष्ठाः ये यज्ञं पान्तरः परस्ताः संवत्सरेणमृतग् स्वस्ति हिरण्यरोपस्य हिरण्यचन्द्रक सर्वे देवा प्रियन्तां सर्वे ऋषय प्रियन्तां सर्वे पितर प्रियन्तां सर्वे ग्रहा प्रियन्ता
सर्वे वेदा प्रियन्तां सर्वे ज्ञा प्रियन्तां न्याहमस्तु शिवमस्तु आयुष्यमस्तु आरोग्यमस्तु अविघ्नमस्तु अचलमैश्वर्यमस्तु यत्तापन्दत्प्रतिहतमस्तु यच्छेयस्तदस्तु समङ्कर्मास्तु शिवपक्षोऽस्तु शिवार्तवः सन्तु शिवानि नक्षत्राणि भवन्तु सर्वकर्म समृद्धिरस्तु सर्वधनधान्य सम्पूर्णमस्तु यजमानस्य मनोवाञ्छा फलसिद्धिरस्तु इष्टकाम्यार्थफलसिद्धिरस्तु यत्पुण्यन्नक्षत्रं तद्वत्कुर्वीदावविषम् यथा वै सूर्य उदेति तथा नक्षत्रं नैति यावदेत्र सूर्यो गच्छेत् यत्र जघन्यं पश्येत् तावति कुर्वीत यत्कारी स्यात् पुण्याः एव कुरुते। ओं भूः ओं भुवः ओं सुवः ओं महः ओं जलः ततः यत्र देवस्य यो यो न प्रचोदयात् वामा भवत्येतेन समृद्धं ब्रह्म गोर्भवस्वरामत्यमया पूर्वोक्तेवं वृषेष्टायामस्यां शुभदितो अस्य देवदेवस्य श्रीमङ्गलाण्डकोटिब्रह्माण्डनायकस्य श्रीमङ्गलात्रिक्षेत्रनिवासिनः श्रीभूषमे श्रीलक्ष्मीनृसिंहस्वामिनः अनुग्रहप्रसादित्यर्थं लोककल्याणार्थं स्वामिनः अनुग्रहप्रसादेन यजमानस्य मनोवाञ्छाफलसिद्ध्यर्थम् इष्टकाम्यार्थफलसिद्ध्यर्थं यजमानस्य जनकलगोत्र श्याम शुभदास्य यजमानस्य जनकुलगोत्रोद्भवस्य उत्तराषाढनक्षत्रजातायाः मकरराशौ जातस्य पवनकल्याण नामधेयस्य यजमानस्य देहेः सम्पूर्ण आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं नारसिंह परिपूर्ण अनुग्रह प्रसादित्यर्थं श्री धन्वन्तरी देव्याः देवताः परिपूर्ण अनुग्रह प्रसादित्यर्थं सम्पूर्ण आयुष्याभिवृद्ध्यर्थं मनोवाञ्छाफलसिद्ध्यर्थं यजमानस्य इष्टकाम्यार्थफलसिद्ध्यर्थं पुण्याहं भवन्तो अभ्रुवन्तो ओं पुण्याहं पुण्यां भवन्तो अभ्रुवन्तो पुण्याहं पुण्यां भवन्तो अभ्रुवन्तो पुण्याहं स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्ददात्यमया पूर्वोक्तेवं अनुशेष्टायामस्यां शुभदितो अस्य देवदेवस्य श्रीमङ्गलाण्डकोटिब्रह्माण्डनायकस्य श्रीमङ्गलात्रिक्षेत्रनिवासिनः श्रीपानकरसिंहस्वामिनः अनुग्रहप्रसादेन यजमानस्य मनोवाञ्छाफलसिद्ध्यर्थम् इष्टकाम्यार्थफलसिद्ध्यर्थं स्वामिनः अनुग्रहप्रसादेन यजमानस्य जनकुलगोत्रोद्भवस्य उत्तराषाढनक्षत्रजातायाः मकरराशौ जातस्य पवनकल्याण नामधेयस्य यजमानस्य देहेः सम्पूर्ण आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थम् अधिदेवता सहित आदित्यादि नवग्रह परिपूर्ण अनुग्रह प्रसादित्यर्थं स्वामिनः श्रीमङ्गलात्रिपानकालसिंहस्वामिनः अनुग्रह प्रसादेन यजमानस्य आयुष्याभिवृद्ध्यर्थम् मनोवाञ्छाफलसिद्ध्यर्थं स्वामिनः अनुग्रह प्रसादित्यर्थं लोककल्याणार्थं पुण्यान्ति भवन्तो अभ्रवन्तु लोकस्वस्ति पुण्यान्ति भवन्तो अभ्रवन्तो लोकस्वस्ति ध्यास्म हव्ये नमसः वसत्या मित्रं देवं मित्रधेयन्नास्तु अनुराधान् हविषा वृद्धयन्तः सतञ्जीवेम शरदस्सवीराः त्रीणि त्रीणि वै देवाना वृद्धानि त्रीणि चन्द्रागुंसि त्रीणि सवनानि त्रय इमे लोकाः ध्यामेव तद्वेद्य एषु लोकेषु प्रतिष्ठते ओं भूः अत्यमया पूर्वोक्तेवनिष्ठायामस्यां शुभदास्य देवदेवस्य स्वामिनः अनुग्रहप्रसादेन सत्यक्रमः सुदर्शननारसिंहस्वामिनः अनुग्रह प्रसादित्यर्थं यजमानस्य जनकुलगोत्रोद्भवस्य उत्तराषाढनक्षत्रजातायाः मकरराशौ जातस्य पवनकल्याण नामधेयस्य सम्पूर्ण आयुष्याभिवृद्ध्यर्थं आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं श्री सत्यक्रमः सुदर्शन नारसिंहसहित धन्वन्तरी देवी देवताः परिपूर्ण अनुग्रह प्रसादित्यर्थं यजमानस्य सर्वसभ्यानां श्री जनसेनापात्ये सर्वसभ्यानां कार्यकर्तॄणां जनसैनिकवीरमहिलानां सर्वेषां यजमानानां च आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थम् अस्मिन् मङ्गलगिरि ग्रामे पत्तने सर्वसभ्यानां सर्वेषां प्रजानां भक्तजनानां च क्षेमस्थैर्यधैर्यवीरविजय अभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं लोककल्याणार्थं स्वामिनः अनुग्रहप्रसादेन सत्यक्रमः सुदर्शन नारसिंहो मकर्माङ्गं पुण्याहं वृद्धिं भवन्तो अवृन्तो मृध्यता ज्ञानवृद्धिं भवन्तो अवृन्तो मृध्यता मृद्धिः समृद्धिः पुण्याहं सर्वसमृद्धिः आपोहिष्टामयो भवस्तान पूज्येतधातन महेरणाय चक्षसे अवस्यपदमौरषट्टस्य वादितेनः शतीरिव मातरः तस्मा अरङ्गमाम भोग्यस्य क्षया इदिन्वथ
आपो जनयथा जनः येन देवा पवित्रेण आस्मानं पुरते सदा येन सहस्रधारेण आवमान्य पुरन्तुमात् आजावत्यं पवित्रं नोद्यामकुण्ठेर्मयुं येन सर्वोपचारान् समर्पयामि वन्दनः वन्दनः गोविन्दचन्द्रसूर्यको देवस्यधीमहि यो यो न प्रचोदयात् वमा भवत्योतिरसं ब्रह्म ऊर्ध्ववस्तु वरम् यमया पूर्वोक्तेवं मनुषेवित्यायां स्यां सुमतिवास्य देवदेवस्य श्रीमद्गलाण्डकोटिब्रह्माण्डनायकस्य अग्रहे प्रत्यने कल्याणगुणाकरस्य वाप्तुमस्तयामस्य निखिल जगद्संहारकारकस्य श्रीमङ्गलात्रिक्षेत्रनिवासिनः श्रीराज्यलक्ष्मी समेत लक्ष्मी नृसिंहस्वामिनः अनुग्रह प्रसादित्यर्थं मत्स्य जमानस्य यनुकुलगोत्रोद्भवस्य उत्तराषाढा नक्षत्रजातायाः मकररासो जातस्य पवनकल्याण नामधेयस्य जमानस्य देहेः संपूर्ण आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं मनोवाञ्छाफलसिद्ध्यर्थं भक्तिज्ञानयोग्यताफलसिद्ध्यर्थं स्वामिनः अनुग्रह प्रसादेन जनसेनापाटे सर्वसभ्यानां सर्वेषां यजमानानां च क्षेमस्थैर्धैर्यवीर्यजायुरारोग्य ऐश्वर्याभिवृद्ध्यर्थम् अस्मिन् मङ्गलगिरि पट्टण प्रजानाम् अस्मिन् राष्ट्रे अस्मिन् देशे भक्तजनानां च क्षेमस्थैर्धैर्यवीर्यजायुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं लोककल्याणार्थं स्वामिनः अनुग्रह प्रसादेन षट्चक्र महासुदर्शन नारसिंह सहित तन्वन्तरी मूलमन्त्र होमाख्यङ्कर दृश्यमानः यजमानस्य मनोवाञ्छाफलसिद्ध्यर्थम् अधिदेवता सहित आदित्यादि नवग्रह परिपूर्ण अनुग्रह प्रसादित्यर्थम् नवग्रह आराधनं च करिष्ये श्रीभानुमस्गोत्रोस्य चिरञ्जीवी नामदेशरमत्याः राधानाम्याः सम्पूर्ण आयुष्यावृत्त्यर्थं यजमानस्य वृत्तिव्यापाराणां निरसनाभियोग्यतावलसित्यर्थम् मनस्सङ्कल्पकार्यत्यर्थं षट्चक्र महासुदर्शन नारसिंह परिपूर्ण अनुग्रह प्रसादित्यर्थं विशेष आराधनं च करिष्ये सूर्यारिष्टेतु संप्राप्ते सूर्यपूजाञ्च कारयेतु सूर्यध्यानं प्रवक्ष्यामि रोगपीडोप शान्तये गोमासत्ये सावर्तमानो निवेशे नमतो भक्तिं च नक्षत्र बच्चों पल्लू ओम आसत्ये सावर्तमानो निवेशे नमतो भक्तिं च हिरण्येन सुतारधेना देवो याति भवना विपश्यन्नो सूर्यग्रहं साङ्गं सायनं सवाहनं दत्नीवती परिवारसमेतं सूर्यग्रहमावाहयामि ओम चंद्रारिष्टेतु संप्राप्ते चंद्रपूजाञ्च कारयेतु चंद्रध्यानं प्रवक्ष्यामि मनः पीडोप शान्तये सोमोत्थेनकुं सोम अर्वन्तमासकुं सोमो वीरङ्करमन्यं दधातु साधन्यं विदत्यकुं सवेम दुष्टवनयोजना तस्मै चन्द्रग्रहं साङ्गं सायनं सवाहनं दत्नीवती पुत्रपरिवारसमेतं चन्द्रग्रहमावाहयामि स्थापयामि पूजयामि जारिष्टेतु संप्राप्ते कुजपूजाञ्च कारयेतु कुजध्यानं प्रवक्ष्यामि भक्तिपीडोप शान्तये ओमग्निर्मूर्धादिवक्पति पृथिव्या अयम् अपागुं प्रेतागुं शेन्वते अंगारकग्रहं साङ्गं सायिदङ्गारकग्रहमावाहयं साङ्गं सायिदं सवाहनं रात्रि पत्नी पुत्र परिवार समेत अंगारकग्रहमावाहयामि उदारिष्टेतु संप्राप्ते उदपूजाञ्च कारयेतु उदध्यानं प्रवक्ष्यामि बुद्धिपीडोप शान्तये ओम उद्भुतस्ताग्ने प्रजाकेन वित्तापूर्ते सकुंतुर्यथा मयञ्च पुनः कृण्वग्रस्ता त्रिजवान् मन्वादागुं सीत्वयन्तुमेदं तद्ग्रहं साङ्गं सायिदं सवाहनं दत्नी पत्नी पुत्र परिवार समेतं बुधग्रहमावाहयामि
गुरुवारिष्टेषु संप्राप्ते गुरुपूजाञ्च कारयेत् गुरुध्यानं प्रवक्ष्यामि विद्यापीडोप शान्तये ओम बृहस्पते दर्योरः आत्मध्यात्मज्ञनेषु देदेशवत्तव्यास्माकं सायितं सवाहनं दत्ति वत्ति पुत्रपरिवारसमेतं बृहस्पति ग्रामावाहयामि स्थापयामि संप्राप्ते शुक्रपूजाञ्च कारयेत् शुक्रध्यानं प्रवक्ष्यामि अत्नीपीडोप शान्तये ओम शुक्रन्ते अन्यद्वेदन्ते अन्यद्विश्वरूप्याः नेत्योरिवासि स्वाहिमायां शिष्पदावा भद्रादे भूषण्यः शुक्रग्रहं साङ्गं सायितं सवाहनं दत्ति वत्ति पुत्रपरिवारसमेतं शुक्रग्रहमावाहयामि स्थापयामि पूजयामि शन्यारिष्टेतु संप्राप्ते शनिपूजाञ्च कारयेत् शनिध्यानं प्रवक्ष्यामि आयुष्कामार्थ सिद्धये शन्नो देवी रविष्टे आपो भवन्तु वेतये श्रेयोर्मिश्रवन्तुनः श्रेयश्चरग्रहं साङ्गं सायितं सवाहनं दत्ति वत्ति पुत्रपरिवारसमेतं श्रेयश्चरग्रहमावाहयामि स्थापयामि पूजयामि आह्वारिष्टेतु संप्राप्ते राहुपूजाञ्च कारयेत् राहुध्यानं प्रवक्ष्यामि चक्षुः पीडोप शान्तये ओङ्कयानश्चित्रा भवतु सदा वृतसखा आगयाजुष्यावता राहुग्रहं साङ्गं सायितं सवाहनं दत्ति वत्ति पुत्रपरिवारसमेतं राहुग्रहमावाहयामि स्थापयामि हेत्वारिष्टेतु संप्राप्ते हेतुपूजाञ्च कारयेत् हेतुध्यानं प्रवक्ष्यामि ज्ञानपीडोप शान्तये ओं केतुर्वण्ण केतवेशो मर्यावेषे संसृतजायिथ हेतुग्रहं साङ्गं सायितं सवाहनं दत्ति वत्ति पुत्रपरिवारसमेतं हेतुग्रहमावाहयामि स्थापयामि पूजयामि शन्नान्धत्तान् वयम्बरग्रे मृतये येषमावाहयामि धात्रेषमावाहयामि नागराजमावाहयामि आवाहिदेवताभ्यो नमः आसनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि औपचारिकस्नानं समर्पयामि लोचवस्त्रोत्तरीयाभरणार्थं तान् समर्पयामि चन्द्रद्वारान्तरादृशानित्यपुष्टाङ्करे श्री ईश्वरेगुं सर्वभूतानां त्वामिवोपक्वयेष्यं दिव्यश्रीचन्दनं समर्पयामि चन्द्रद्वारान्तरादृशानित्यपुष्टाङ्करे श्री ईश्वरेगुं सर्वभूतानां त्वामिवोपक्वयेष्यं दिव्यश्रीचन्दनं समर्पयामि परिमलधूपमाग्रापयामि ज्योतिष्य देवानां तेजसप्रभः भास्करो महातेज दीपोऽयं प्रतिगुह्यताम् मे धूपाश्रविणो दिव्यधूपादिवासिताः पूता ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः परिमल धूपमाग्रापयामि धूपाश्रविणो दिव्यधूपादिवासिताः पूता ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः परिमल धूपमाग्रापयामि दीपं दर्शयामि धूपदीपानन्तरम् अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्वामिनः अर्चना कैङ्कर्य साफलयत्यर्थं सर्वशान्त्यर्थं मधुरसफलान् निवेदयामि भूतफलान् निवेदयामि कदलीफलान् निवेदयामि काश्मीरफलान् निवेदयामि ॐ ॐ ॐ ॐ ॐ नवग्रहदेवताभ्यो नमः फलान् निवेदयामि पानीयं समर्पयामि आचमनीयं समर्पयामि ताम्बूलं भोगे बलैश्च कर्पूरे नागवल्लीदलैरितमुक्ताचूर्णसमायुक्तं ताम्बूलं मृदुक्यदा ताम्बूलं समर्पयामि नीराजनं दर्शयामि ओम आदित्याय सोमाय मंगलाय बुधाय गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः नागिने नमः नवग्रहदेवताभ्यो नमः नीराजनं दर्शयामि नीराजनाचमनीयं समर्पयामि नमस्कारोमि गोविंद गोविंद सर्वोपचाराणि समर्पयामि ओम विष्णुस्तां रक्षतु चक्रवोर्ध्वं दनः पूर्वगं शक्तिर्दक्षिणम् अपरंगदोदे चेर्नंदकोदस्थाद्वासिके
अन्तरेष्वितरेस्राः विघ्नाधीशो प्रसादादिन्द्रो भयात् दुर्गाद्यमो वरुणो विक्रमात् वेदोर्दक्षयात् श्रीसर्वाभ्यभूनाभ्य सम्यक् सुमनसः सर्वे रक्षन्तु विघ्नाधीशो प्रसादादिन्द्रो भयात् दुर्गाद्यमो वरुणो विक्रमात् वेदोर्दक्षयात् श्रीसर्वाभ्यभूनाभ्य सम्यक् सुमनसः सर्वे रक्षन्तु। ओम भूः भुवः वों सुवः वों महः वों जलः वों नभः ओम सत्यं दक्षवरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओम भोज्योतिरसमृतं ब्रह्म ओर्भवस्य वरामदेवस्य श्रीमृगाण्डकोटिब्रह्माण्डनायकस्य श्रीमङ्गलाद्रि आनकालनृसिंहस्वामिनः अनुग्रहप्रसादित्यर्थं श्रीराजलक्ष्मी समेत लक्ष्मी नृसिंहस्वामिनः परिपूर्ण अनुग्रहप्रसादित्यर्थं यजमानस्य जनकुल गोत्रोद्भवस्य उत्तराषाढा नक्षत्र जाताय मकर राशो जातस्य पवन कल्याण नामधेयस्य देहे संपूर्ण आयुष्याभिवृद्ध्यर्थं आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं स्वामिनः अनुग्रह प्रसादेन षट्चक्र महासुदर्शन नारसिंह परिपूर्ण अनुग्रह प्रसादेन विशेषेण धन्वन्तरी मूलमन्त्र होमात् किङ्करमुच्यमानः यजमानस्य मनोवाञ्छा फलसिद्ध्यर्थम् अस्मिन् जनसेनापाठीनां सर्वसभ्यानां सर्वेषां अस्मिन् मंगलगिरे पत्तन प्रजानां भक्तजनानां च अस्मिन् देशे अस्मिन् राष्ट्रे भक्तजनानां च क्षेमस्थैर्धैर्यवीरविजय अभयायुरारोग्य ऐश्वर्यावृद्ध्यर्थं लोककल्याणार्थं क्रियमाण स्वामिनः षट्चक्र महासुदर्शन नारसिंह धन्वन्तरी मूलमन्त्रहोमः किङ्करमुच्यमानः शेष आराधनं च करिष्ये। ओम नमस्कार। ओम बिंदु त्रिकोण वसकोण दशार युग्म मन्वश्रणागतल षोडश पत्र युक्तम पुत्रत्रयं च धरणी सदनत्रयं च श्रीचक्रराज उदित परदेवतायाः ओम दक्षयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं भेषजम् छिन्नो अस्तु द्विपदे सिंचतुष्पदे ओम शांति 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 सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति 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 ओम विष्णोर्नकं वीर्याणि प्रवोदिन्यः पार्थिवानि यममे रजागुंसियो अस्कभाय दुत्तरगुं सदस्तं विजक्रमानश्रेधोरुकाय विष्णोरराटमसि विष्णो पृष्ठमसि विष्णोऽस्न्यप्रेस्थ विष्णोस्योरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा तदस्य प्रियमविबाधोऽस्य नरो यत्र देवयवो वदन्ति गुरुक्रमस्य सैमन्दुरिन्धा विष्णोः पदे परमे मध्वमुत्सः तद्विष्णुस्तवते वीर्याय तवो न भीमः कुचरो गिरिष्ठाः यस्योरुषदृषु विक्रमणे स्वदीक्षयन्ति भवनानि विश्वा रोमात्रया तनुवावृधारणते महित्वमन्वष्टवन्ति एते विद्मरजसे पृथिव्या विष्णो देवत्वं परमस्य विश्वे विचक्रमे पृथिवीमेष एतां क्षेत्राय विष्णुर्मनुषेददस्यन् अरुणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे सिञ्चतुष्पदे ओम शान्ति शान्ति शान्तिः पृथिवी शान्ता साक्षिणा शान्ता सा मे शान्ता शुचगुं समयतु अन्तरिक्षगुं शान्तं तद्वायुना शान्तं तन्मे शान्तगुं शुचगुं समयतु पृथिवी शान्तिरन्तरिक्षगुं शान्तिर्द्यौ शान्ति दिशः शान्तिरवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापश्शान्तिरोषधय शान्तिर्वनस्पतयः शान्तिर्गौ शान्ति प्रजा शान्तिरश्व शान्तिः पुरुषः शान्तिः ब्रह्म शान्ति
ब्राह्मण शांति शांतिरेव शांति शांतिर्मे अस्तु शांतिः आभिर्कीर्तिर्यदतो नभो नमाप्याजय हरिभो वर्धमानः यदा स्तोतृभ्यो महिभोत्रार्जासि भूतिष्ठवाजो अददे स्याम ब्रह्मभ्रावादिस्म तन्नो माहासीत् हर्याप्य अनन्तरायाय सर्वस्तोमोदिनार्थमुत्तममहद्भवति सर्वस्याब्धि सर्वस्य सिद्धि सर्वमेव तेनाप्नोति सर्वं जयति सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्योः नमाम्यहं सुदर्शन महाज्वाल कोटिसूर्य समप्रभ अज्ञानान्धस्य मे देव विष्णोः मार्गं प्रदर्शय నేను చెబుతూ ఉంటాను మనసులో సుదర్శనాయ నమః అనుకుంటూ ఒక్కొక్క పుష్పాన్ని స్వామివారికి మనసులో ఓం సుదర్శనాయ నమః ఓం స్వామినే నమః దివ్యచరణారవిందయోః విశేష పూజాం చ కరిష్యే ఓం కేశవాయ నమః ఓం నారాయణాయ నమః ఓం మాధవాయ నమః ఓం గోవిందాయ నమః ఓం విష్ణవే నమః ఓం మధుసూదనాయ నమః ఓం విక్రమాయ నమః ఓం వామనాయ నమః ఓం శేషరాయ నమః ఓం ఋషికేశాయ నమః ఓం పద్మనాభాయ నమః ఓం दामोदराय नमः ओं संकर्षणाय नमः ओं वासुदेवाय नमः ओं प्रद्युम्नाय नमः ओं अनिरुद्धाय नमः ओं पुरुषोत्तमाय नमः ओं मदोक्षजानारसिंहासुजनार्दन उपेन्द्राय नमः ओं हरये नमः ओं सुदर्शनाय नमः ओं सहस्राराय नमः ओं सहस्रादित्यसङ्काशाय नमः ओं सहस्रास्त्राय नमः ओं सहस्रघातकाय नमः ओं महाविष्णुस्वरूपिणे नमः ओं महाराक्षसमर्दनाय नमः ओं महाप्रत्यगुलाय नमः ओं महाभीषणाय नमः ओं महाभीकराय नमः ओं महाकोलाहलाय नमः ओं महाट्टहासाय नमः ओं महाकरालाय नमः ओं महाघोराय नमः ओं सर्वतीर्थमयाय नमः ओं सर्वतीर्थरक्तप्रभाय नमः ओं ललदिव्यलीलालोलाय नमः ओं धिमि धिमि खलु खलु चरणाय नमः ओं कल्पान्ताग्निज्वालाय नमः ओं त्रिनेत्र त्रिशूलधारिणे नमः ओं मधुकैटवसंहारिणे नमः ओं पूर्वासोकर्विवञ्चनाय नमः ओं प्रतिपादिमुखस्तम्भनाय नमः ओं परमन्त्र निकत्रे नमः ओं परयन्त्र प्रवेदकाय नमः ओं नारसिंहाय नमः ओं महासिंहाय नमः ओं दिव्यसिंहाय नमः ओं महाबलाय नमः ओं रुद्रसिंहाय नमः ओं महादेवाय नमः ओं स्तम्भजाय नमः ओं उग्रलोचनाय नमः ओं रौद्राय नमः ओं सर्वाद्भुताय नमः ओं श्रीमते नमः योगानन्दाय नमः ओं त्रिविक्रमाय नमः ओं हरये नमः ओं कोलाहलाय नमः ओं चिक्रिणे नमः ओं विजयने जयवर्धनाय नमः ओं पंचारणाय नमः ओं परब्रह्मणे नमः अघोराङ्घोरविक्रमाय नमः ओं ज्वलनमुखाय नमः ओं ज्वालामालिने नमः ओं महाज्वालाय नमः ओं महाप्रभवे नमः ओं नितराक्षान्दास्राक्षान्निरीक्षां प्राप्नामः महाद्रंष्टायुधाय नमः ओं प्राज्ञाय नमः ओं चण्डगोपाय नमः ओं सदाशिवाय नमः ओं हिरण्यकशुत्वंशिने नमः ओं दैत्यदानवञ्जनाय नमः ओं बलभद्रामः सुभद्रकाय नमः ओं करालाय नमः ओं विकटाय नमः नमः ओं सर्वकर्तृकाय नमः ओं नारायण नारसिंहाय नमः ओं नारायण दिव्यसिंहाय नमः ओं नारायण नागसिंहाय नमः ओं पूर्णसिंहाय नमः ओं सिंहाभीषणभद्रसिंहाय नमः ओं उज्ज्वल नेत्रसिंहाय नमः ओं कल्पितकल्पसिंहाय नमः ओं कामदकामसिंहाय नमः ओं
गलाद्रिलक्ष्मी नृसिंहस्वामिने नमः दिव्यचरणारविन्दयोः विशेषपूजान् समर्पयामि। ब्रह्मपवित्रेण तथा सूर्यस्य रश्मिभिः परिमलधूपमाग्रापयामि। दीपं दर्शयामि धूपदीपानन्तरम् अर्घ्यं समर्पयामि आचमनीयं समर्पयामि अर्चना कैङ्कर्यसाफलमित्यर्थं सर्वशान्त्यर्थम्। वासुदेवाय नमो विष्णवे नमः स्वामिने नमः नारिकेलशकलां पानीयं समर्पयामि आचमनीयं समर्पयामि। मुखे परैश्च कर्पूरैर्नागवल्लीधरेन्द्रं चूर्णसमायुक्तं ताम्बूलं प्रदूक्यतां ताम्बूलं समर्पयामि स्वामिने नमः नीराजनं दर्शयामि। ॐ सुदर्शनः आचार्यकोटिसूर्यसमप्रभा ज्ञानान्धस्य मे देवा विष्णोर्मार्गं प्रदर्शय सम्राजं च विराजं चाभिषेयासनागृहे वीराजयामुखेतया सृजामसि नीराजनानन्तरं शुद्धा आचमनीयं समर्पयामि नमस्करोमि गोविन्द गोविन्द। ओम तद्विष्णु परं सदा पश्यन्ति सूर्यः दिवेव चक्षुरादधं तद्विप्रासो पञ्चभोजा कृपाकं तस्मिन्धते विष्णोर्यत्परमं पदं नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् वज्रनखाय विद्महे तेजस्कृष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् धराय विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् दर्शनाय विद्महे महाज्वालाय धीमहि तन्नः शक्र प्रचोदयात् पूर्वोक्त संकल्प प्रकारेण सिंहायमानस्य जनकुलगोत्रोद्भवस्य उत्तराषाढा नक्षत्रजाताय मकर राशौ जातस्य पवन कल्याण नामधेयस्य देहे संपूर्ण आयुष्याभिवृद्ध्यर्थम् आयुरारोग्य ऐश्वर्याभिवृद्धिरस्तु। षट्चक्र महासुदर्शन नारसिंह सहित धन्वन्तरी देव्या देवताः परिपूर्ण अनुग्रह प्रसादेन संपूर्ण आयुष्याभिवृद्धिरस्तु मनोवाञ्छा बलसिद्धिरस्तु। आयुष्याभिवृद्ध्यर्थं जमानस्य मनस्संकल्पविकारेत्यर्थं श्रीमानस्य उदयपावनस्वोत्रकोस्य चिरञ्जीविनामदेशरमज्ञाः राधानाम्याः चाणक्यनामदेशस्य श्रीशानाम्याः वेदान्तनागक्षरनामदेशस्य रवीन्द्रनाथनामदेशस्य शिवकुमारनाम्याः वेदमार्षगोत्रोद्भवस्य सुमन्नामदेशस्य हरिप्रियङ्कानाम्याः सहस्रानाम्याः सितारानाम्याः मुम्बैमस्मासुदेव्य स्वदीभिनोदुरोणे आयाहि रीतये वृणानो हव्यदातये भवता दक्षिबर्हिषि अयन्ते योनितो जातो अरोजधाः अञ्जानन्नकारोहाथानो वृद्धयारयम् वैगृह्णाम्यग्ने अग्निगुण्डाय स्पोषाय सुप्रजास्ताय वीर्याय प्रजामयवत्योधां निरिष्टास्याम तनुवासि वीराः दोनो अग्निधर्मवत्सन्धर्मत्यो मध्यामुपाविवेश तमात्मं परिगृह्णीमहे वयं मासो अस्माकम् अवहाय परागात् कर्मणेवान् देवेभ्यः शिकेयं तमापशिवाः वितेन मुञ्जस्वा अनुमतेन मुञ्जस्वा सरस्वतेन मुञ्जस्वा देवसविता प्रसुवा सन्तुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ ब्रह्मजज्ञानप्रथमं पुरस्तात् विषीमतस्रुतो वेन आवह स बुद्धिया उपमा अस्य विष्ठास्तस्य योनिः असतश्च विवाह। ओम भो ब्रह्मा नमावाहयामि ओम भो प्रजापतिमावाहयामि ओम सुभपितामहमावाहयामि ओम भोद्भवस्वाहिरण्यगर्भमावाहयामि ब्रह्मणे नमः। आसनं परिकल्पयामि सोमो धेनुं सोमो अर्वन्तमासिं सोमो वीरं कर्मण्यं दधातु साधन्यं विदध्यं समें विदुष्टं निजोत्रा तस्मै ओम भो सोममावाहयामि भवरिज्ञानगोविन्दमावाहयामि चन्द्रमावाहयामि सोमाय नमः। आसनं परिकल्पयामि ब्रह्मणे नमः सोमाय नमः। सर्वोपचारान् समर्पयामि।
स्वामिने नमः सर्वोपचारान् समर्पयामो भोपदे भवनपदे महतो भूतस्य पदे ब्रह्मानन्दावृणीमहे अहं भोपतिरहं भवनपदे महतो भूतस्य पदे यज्ञपतिरात्मिजङ्गनिष्यामि देवसंतरे अन्वावृणते बृहस्पतिदैव्यं ब्रह्मानन्दरहं मनसे प्रब्रवीमि अनागायत्र्ये गायत्री तिष्ठे तिष्ठे पंक्ति मुनि प्रजापते प्रजापति विश्वेभ्यो देवेभ्यो विश्वे देवा बृहस्पते बृहस्पति ब्रह्मणे ब्रह्मभोद्भवस्वः तत्सदेवानां ब्रह्माहं मनुष्याणां बृहस्पते किंगोपाय ओम भवदेवो नमः हतो भूतस्य वदे सोमकं राजानन्तावृणीमहे अहं भवनमदं भूतस्य वदे यज्ञपतिरात्मजङ्गनिष्यामि देव सवितरे दत्तावृते बृहस्पतिदैव्यं सोमन्द्रहं मनसे प्रप्रवीमनो गायत्र्ये गायत्री देवेभ्यो विश्वे देवाय सोमभूद्भुवस्वः नित्यानमहामन्त्रस्यागस्य भगवान् ऋषिः शासनो देवता अम्बीजं स्वाहा शक्तिः सुदायरन्ताशनं प्रीत्यर्थजलेभ्योगः त्रिभुवनगाभ्यां महातेजोराशिभ्यां गोम्राक्षामस्माभ्यां रुद्धरायणां गाभ्यां सहस्राक्षगणिकाभ्यां विश्वाधाभ्यां नमः त्रिभुवनगाभ्यां उदयाय नमः तेजोराशे स्वाहा गोम्राक्षाशिकाय रुद्धराय गौजायं सहस्राक्षगणिका विश्वाधास्राय उद्भवस्वरां गन्धः ध्यानं ध्यानं प्रवक्ष्यामि सर्वहोमार्थसिद्धये सप्तहस्तशृंग सप्तदिक्पोर्विशीर्षिणः प्रभृन्नवदनशिखाशीलस्मृतिस्मृतः स्वाहान्तु दक्षिणे वाश्वे देवीं भामेश्वधां तथा विप्रदक्षिणहस्तैस्तु शक्तिवन्नं सृजन् सर्वम् अमरं वदनं वामे कृतभात्रं धारयन् एषा रोदन्वितावस्थं गौरवन्नं महोदशम् ॐ भ्रद्वजं लोहिताक्षं भक्ताच सर्वकामकम् आत्माभिमुखमासीनं एवं ध्यायेदुदाशनं विघ्नरोपधरं विष्णुमग्निमण्डलमध्यगम् शङ्खचक्रधरं देवं शुद्धजाम्बोऽन्तप्रभं सर्वयज्ञवयं देवं वेदाङ्गोपाङ्गशोभितं लक्ष्म्या सह सुखासेन ध्यायेदग्निपतिं हरिं ध्यात्वाग्निमण्डलन्तस्या ध्यायेत् मध्ये प्रभां शुभां तथा मध्ये सन्ध्यायेदासीनं वाजनाभ्यां वसन्तेन श्यामकौशल्या कृतकाञ्चनशोभिने लक्ष्मीपरां देवीं स्वाहां ध्यायेत् समन्त्रविदो नवधूर्वदलस्यामा रक्तकौशल्यवासिनी सुखभोगासनासीनां सुधामेव प्रभावये एष हि देवप्रदां सर्वा पूर्वो हि जात सौगर्भे अन्तः स विजायमानस्यमानं प्रत्यन्थः तिष्ठति विश्वतो मुखः अग्निर्मुखो भव सुप्रसन्नो भव स्थिरासनगुरो अग्निमलङ्कृत्या ॐ इन्द्राय नमः अग्नये नमः वाय नमः नमः वरुणाय नमः वायुवे नमः वेदाय नमः ईशानाय नमः ॐ ब्रह्मणे नमः सोमाय नमः परदें धृत्वा वायुव्यादात्रेयान्तं स्वाहा हरित्यादीशानान्तराय स्वाहा नये स्वाहा सोमाय स्वाहा लोमहजातरवे पुरस्तादग्निर्भिकर्मक्रियमाङ्गक्षेणम् अब्धिशक्ते चादत्तातयागास्तामृषान्तरे स्वाहा आदिरश्ये विगतदेहं वितरणि इति आन्ताकं संक्रान्ते महत्स्वाहा सुंदरं जय स्वाहा साधन जय स्वाहा ओम भो स्वाहा ओम भव स्वाहा ओम भव स्वाहा ओम भवस्व स्वाहा येन ताधिकारयानस्य देवप्रियाग्ने स्वाहा सोमाय स्वाहा सोमाभ्यां स्वाहा प्रजापते स्वाहा ब्रह्मणे स्वाहा गाय स्वाहा वसुभ्य स्वाहा वृभ्य स्वाहा स्वाहा अपोपस्पृश्य श्री महाविष्णवे स्वाहा भद्रे स्वाहा प्राय स्वाहा विनाय स्वाहा आदित्येभ्यः स्वाश्विभ्यां स्वामौष्टे स्वाक्षाय स्वाहा श्री सोमाय स्वाहा महासुदर्शनयज्ञाय स्वाहा नैऋत्येभ्यो देवेभ्यः सर्वदेवेभ्यः स्वाहा ओम भो स्वाहा ओम भव स्वाहा ओम भव स्वाहा ओम भूर्भुवस्सुः स्वाहा विधानतते बलं समोरवस्य वाकुंसुरे स्वाहा श्रीमदावयक्रमे विष्णुर्गोपादाभ्यः धर्माणि धारयन् स्वाहा कृष्णा कर्माणि वत्सरेतो अवृतानि वस्महे इन्द्रसैजसखा स्वाहा कृष्णो परमं पदं सदा वस्यन्ति सूरयः
दिवीव चक्षुरादल जाग्रवागुन्दस्समिन्धते विष्णोर्यत्तरमम्बरग्रस्ताः ॐ भूस्ताः ॐ भवस्ताः ॐ सुवस्ताः ॐ भवद्भवस्वस्ताः ॐ विष्णोर्वीर्याणि प्रबोधिन्यः पार्थिवानि ममे रजागुंस्यो अस्कभायुत्तरगुं सतस्थम् चक्रमानस्तेथोरकाय विष्णोरराडमसि विष्णो पृष्ठमसि विष्णोश्च प्रेस्त विष्णास्योरसि विष्णो भ्रवमसि वैष्णवमसि विष्णवे स्वाहा तस्य प्रियमद्वादोऽस्य नरो यत्र देवयवो वदन्ति पुरक्रमसैवन्दरिष्ठा विष्णो पदे परमे मद्भवत्सस्ताः तद्विष्णुस्तवते वीर्याय मृगोण धीमः कुचरोगरिष्ठाः यस्योरुषदृशविक्रमणे स्वदिक्षयन्ति भुवनानि विश्वास्ताः मात्रया तन्वावधाननते महित्वमद्वश्नुवन्ति भेदे विद्धनसे पृथिव्या विष्णो देवत्वं परमस्य विश्वे स्वाहा चक्रमे पृथिवीमेषयेतां क्षेत्राय विष्णुर्मनुषेतदस्यन्न वासोऽस्य कीरयोजना संरक्षिति कुंसृमाजकारस्ताः इत्येव पृथिवीमेषयेतां चक्रमे सतर्च संमहित्वा विष्णुरस्तु तव सप्तमीयां देशकुर्यस्य सविरस्य नामस्ताः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रः सभूमिं विश्वतो वृत्ताद्य तिष्ठदशां कुलकृस्ताः पुरुष एवेदगुं सर्वं यद्भूतं गच्छभव्यं तामृतत्वस्येषा नो यदन्नेनातिरोहति स्वाहा एतावानस्य महिमा नोत्याय पुष्यपूर्वः आदोऽस्य विश्वा भूतानि त्रिपादस्यामृतन्ति विस्ताः त्रिपादोद्भवते पुरुषपादोऽस्येह भवात् पुनः ततो विश्वं व्यग्रामशासनाशनेऽभिस्ताः त्रिपादोद्भवते पुरुषपादोऽस्येह भवात् पुनः ततो विश्वं व्यग्रामशासनाशनेऽभिस्ताः स्माद्विराजजायते विराजो अधिपूर्यः सजातोऽत्यनिश्चितमुश्चाद्धो मदोपरस्ताः यत्पुरुषेण हविषा देवा यज्ञमदन्वद सन्तो अस्यासीताज्यं भीष्म यस्य रक्तविस्ताः सप्तास्यासन् परिथयते सप्तसमिधकृताः एवा इत्यज्ञन्तन्वानावघ्नं पुरुषं वसुग्रस्ताः अयज्ञं बर्हिणि प्रोक्षं पुरुषं जातमकृतः येन देवा ऐदन्तसाध्यार्षयश्च यस्ताः स्माद्यज्ञात् सर्वभूतो यस्यामानिभिरे दागुंसि तस्माजायतस्ताः तस्मादस्ताजायन्त एकेतो भयान्तः आवो हरिग्निरे तस्मात् जाता अजावयस्ताः यत्पुरुषं वरतः कल्पयन् मुखं किमस्य गो बाहो कालूरूपादावच्छेदे स्वाहा ब्राह्मणोऽस्य मुखमासीत् बाहुरादिन्यक्तः पूर्वोदस्य यद्वैस्य पुभ्यां सूत्रो अजायत स्वाहा इन्द्रवामनसो जातश्चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत स्वाहा आभ्या आसीदन्तरिक्षं शेष्णोद्यौ समवर्तत अभ्यां वो मृत्युश्रोत्रा तथा लोकाकुम्मकल्पयन् स्वाहा एताहमेतं पुरुषं महान्तमादित्यवर्णं तपसत्तवारे दुर्वालोकानित्येनो नामानि कृत्वा स्वाहा नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् स्वाहा ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् स्वाहा विष्णोन्नतं वीर्याणि प्रबोधिन्यः पार्थिवानि वेदजागुंसि अस्कभायुत्तरं सतस्तं विचक्रमानस्तेथोर्गाय विष्णोर्राडवसि विष्णो पृष्ठमसि विष्णोश्च प्रेष्ठा विष्णोस्योरसि भ्रवमसि वैष्णवसि तवेत्पास्ताः तस्य प्रेमपादोऽस्य नरा यत्र देवयवो वदन्ति परिक्रमसैकन्तथा विष्णो पदे परमे मद्भवत्सस्ताः तद्विष्णुस्तवते वीर्याय मृगो न भीमः कुचरोगरिष्ठाः यस्योरुषदृशविक्रमणे सुदक्षयन्ति भुवनानि विश्वास्ताः रामात्रया धनुवावधाननते महित्वमन्वष्टवन्ति भेदे विद्मनसे पृथिव्या विष्णो देवत्वं परमस्य विश्वे स्वाहा विचक्रमे पृथिवीमेष एतां क्षेत्राणि विष्णुर्मनुषे सदस्यन् निवासोऽस्य योजना सर्वक्षेत्रमाधिकारस्ताः यद्देव पृथिवीमेष एतां विचक्रमे सतर्च संमहित्वा विष्णुरस्तु तव सप्तमीयां देशकुर्यत्यस्तस्य नामस्ताः ॐ भूस्ताः ॐ भवस्ताः ॐ सवस्ताः ॐ भवस्ताः
ओम हिरण्यवर्णां धरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मी यातवेदो ममावह स्वाहा ममावह जातवेदो लक्ष्मीर्मनपगामिनी यस्यां हिरण्यं विन्देयं गामश्वं पुरुषाणहं स्वाहा विश्वपूर्वामृतमध्यां हस्तिनादप्रभोदिनी श्रियन्ते वेमपक्वये श्रीमादेवे त्रिषतां स्वाहा आंसोस्मितां हिरण्यप्राकारामात्रां ज्वलन्ते नृत्तां दर्पयन्ते अग्ने स्थितां पद्मवर्णां तामिवोपक्वये श्रियं स्वाहा चन्द्रां विशसाज्वलन्तीं श्रीं लोके देवदुष्टावतारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां तां वृणोमि स्वाहा आदित्यवर्णे तपसोऽपि जातो वनस्पतिस्तमवृक्षोदबिल्वः तस्य फलानि तपसानन्दन्ति मायान्तरायाश्च वाक्या लक्ष्मी स्वाहा उपैतु मां देवसखः कीर्तिश्च विनाशः यादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुग्धिं ददातु मे स्वाहा चित्तिमासा कलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतिमसवृद्धिं सर्वाणि तत् मे गृहात् स्वाहा नित्यपुष्टां करीषिणे ईश्वरेकं सर्वभूतानां त्वामिवोपक्वये श्रीं स्वाहा इन्द्रां प्रकाशमनसक्का ममाकूतिं वाचः सत्यमधीमहि सोनां रूपमन्नस्य महिष्ये स्वाहा तमेन प्रजा भूतामि सम्भवकृतमा यं वासे मे कुले मातरं वत्समालिनी स्वाहा आपश्रुजन्तु स्निग्धानि प्रेतमसमे गृहे च देवे मातरं श्रियं वासे मे कुले स्वाहा आभ्रां पुष्करिणीं पुष्टिं पिङ्गलां वत्समालिनी चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा आद्रां यक्षरिणीं यज्ञं सुवर्णां हेममालिनी पूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ताम् आवह जातवेदो लक्ष्मीर्मनवगामिनी यस्यां हिरण्यं प्रभूतं गावो दास्योष्टां देयं पुरुषाणहं स्वाहा पद्मप्रिये पद्मिनिपद्मास्ते पद्मालये पद्मतरायताक्षी विष्णुप्रिये विष्णुमनोनुकूले त्वत्पादपद्ममहितन्निरक्ष स्वाहा श्रिये जातस्य आनर्यायस्य वयोजनदृग्भदादेशे अमसारां दत्तवामन्यत्याग्रां दत्तो स्वाहा स्वादेव्ये विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा महालक्ष्मी सर्वैश्वर्यं देहि देहि दापय दापय स्वाहा सुदेव सुधारे वसकरे धनकरे धान्यकरे सौभाग्यकरे साम्राज्यकरे स्वाहा महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा महालक्ष्मी सर्वैश्वर्यं देहि देहि दापय दापय स्वाहा सुदेव सुधारे वसकरे धनकरे धान्यकरे सौभाग्यकरे साम्राज्यकरे स्वाहा महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा महालक्ष्मी सर्वैश्वर्यं देहि देहि दापय दापय स्वाहा सुदेव सुधारे वसकरे धनकरे धान्यकरे सौभाग्यकरे साम्राज्यकरे स्वाहा महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा ॐ श्रीं ह्रीं क्लीं ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा महालक्ष्मी सर्वैश्वर्यं देहि देहि दापय दापय स्वाहा सुदेव सुधारे वसकरे धनकरे धान्यकरे सौभाग्यकरे साम्राज्यकरे स्वाहा महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा महालक्ष्मी सर्वैश्वर्यं देहि देहि दापय दापय स्वाहा सुदेव सुधारे वसकरे धनकरे धान्यकरे सौभाग्यकरे साम्राज्यकरे स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि
नो लक्ष्मी प्रचोदयात् स्वाहा ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमस्ताः महालक्ष्मी महालक्ष्मी सर्वेश्वर्यं देहि देहि दापय दापय स्वाहा वसुदेव वसुधारे वसकरे धनकरे धान्यकरे सौभाग्यकरे साम्राज्यकरे स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमस्ताः महालक्ष्मी महालक्ष्मी सर्वेश्वर्यं देहि देहि दापय दापय स्वाहा वसुदेव वसुधारे वसकरे धनकरे धान्यकरे सौभाग्यकरे साम्राज्यकरे स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा ओम भोस्वाहा ओम भवस्वाहा ओम सवस्वाहा ओम भवस्वाहा ओम श्री श्री स्वाहा ओम भौमिर्भोग्नाद्योर्वरिणां करक्षं महित्वा मस्ते देव्ये देक्ष्यमन्नादमन्नाध्यायादे स्वाहा आयङ्गो पृष्टिरक्रमे दशनन्मातरं पुनः करञ्च प्रयन्सवस्ताः श्रद्धाविराजवाक्पदङ्गानिश्चे नृत्यस्य वहाद्यविस्ताः तस्य प्राणादभावत्यन्तस्य रुद्रोजना यज्ञन्महिषस्वस्ताः क्रुद्धपरावपुञ्जनायतमद्य सुगन्धमग्ने गन्धवपनस्तोत्रे मयावशिष्टाः यत्ते मन्यवराब्धस्य पृथ्वीमुनदध्वसे आदित्या विश्वे देवावसवस्य समावरन् स्वाहा देविने देवे वसुन्धरास्या वसुधा देवी आसवे ब्रह्मवर्चसत्पुरां श्रोत्रपितृ स्वाहा देवी हिरण्यगर्भिणी देवी प्रसोदरे सने सत्यायने सिद्धस्वाहा रुद्रवती सावित्रीहणो देवी मुक्तिके महाधरणे महोद्यतस्ताः यज्ञे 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 विशेषणे रुद्रवत्ये व्याजने सदस्ताः आयुपरे तोषये स्वयं धाराया सत्यं सौपरि दत्तंगाय स्वाहा रुद्रवत्ये महे देवे माधवे माधवप्रिया लक्ष्मी प्रियसखे देवे नमामि स्वाहा ओम धनुर्धराय विद्महे सर्वसिद्धेय धीमहि तन्नो धरा प्रचोदयात् स्वाहा एकाक्षरमुच्चरिता दिशोमे शुद्धयातिः नरेण एकः संविष्टभूतपदे पुराण प्रत्यञ्च एको भवनस्य गोप्ता स्वाहा विश्वेणमग्नं पदवे कवीनां सञ्जातवेदा भवनस्य नादः यजध्वमग्रे हिरण्यरेखा यज्ञत्वमेकैकविपुराण स्वाहा ज्ञानप्रचोदयद्भवनस्य यो निर्गात्मया एकमदेन विश्वम् अंबिष्टभौर्यो निरवाकं सुगन्धकुमार एको विशिखस्वतन्त्रस्वाहा यज्ञभानुसर्गाकवनुव्योमान्तरे आसि हिरण्यगर्भः आसाद्वयो मित्रजमानक्षकुमारत्वमरिष्टने स्वाहा संवत्सरभूतपरिस्तमेकामप्रजानादिहितोमे स्वाहा स्तधाय चमधत्करोति स्वाहा धातानि धाता ववनस्वन्नामित्रवराहोदनिरहत्या भूतं भविष्यकृते क्रयस्य कालक्रमस्तं परमाक्षरं च स्वाहा विजययोगोपनिषत्पदम् सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नः प्रचोदयात् स्वाहा ओम सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नः प्रचोदयात् स्वाहा
दर्शनाय विद्महे महाज्वालाय धीमहि अन्नश्चक्र प्रचोदयात् स्वाहा। ओम धन्वानागा धन्वानाजिज्जाये मदन्वानातीव्रा समदो ओजेम धनुषिद्रो ओरपगामङ्क्रोना धन्वाना सर्वा आवृजो ओजेम ओम धन्वानागा धन्वानाज्जाय धन्वानातीव्रा समदो ओजेम धनुषिद्रो ओरपगामङ्क्रोना धन्वाना सर्वा आवृजो ओजेम स्वाहा। ओम वासुदेवाय पुण्यामृतकलशहस्ताय धीमहि नो धन्वन्तरि प्रचोदयात् स्वाहा। ओम वासुदेवाय विद्महे अमृतकलशहस्ताय धीमहि नो धन्वन्तरि प्रचोदयात् स्वाहा। ओम इदं विष्णुर्विचक्रमे त्रयधाम देवदं समोरवस्य वांसरे स्वाहा। एडिमदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा। कर्माणि वत्सदेतो अवृतानि वस्पशे विद्रसे च सखा स्वाहा। कृष्ण परमं पदकं सदा वस्यन्ति सोरयः दिवे वचक्षरात्मकस्वाहा। अग्निप्रासो वज्रगोजा प्रभागं तस्य विन्धते कृष्णार्यत्परमं पदकस्वाहा। ओम विष्णुः सर्वेषामधिपति परमपुराणः हरो लोकानां चितोदितात्मं भवते भवाय स्वाहा। सर्वेषामन्तरात्मा तस्त्वस्तुषा जङ्गमो जङ्गमाना विभुर्विभूरां विभवो भवाय स्वाहा। ओम कायाभिषोहितो भविष्यन्तसूर्या चित्यमानया अनादवेरकुं सतताय मुख्यस्वाहा। ओम सुदर्शनाय विद्महे महाज्वालाय धीमहि अन्नश्चक्र प्रचोदयात् स्वाहा। क्षेत्रनिवासिनः श्रीपानकालनृसिंहस्वामिनः अनुग्रह प्रसादित्यर्थं स्वामिनः अनुग्रह प्रसादेन यमानस्य मनोवाञ्छाफलसिद्ध्यर्थं यजमानस्य जन्मगोत्रोद्भवस्य उत्तराषाढानक्षत्रमकरराशोजातायाः पौर्णकल्याणनामधेयस्य यजमानस्य शरीरेः सम्पूर्ण आयुरारोग्यैश्वर्यावृत्त्यर्थं मनोवाञ्छाफलसिद्ध्यर्थं आयुरारोग्यैश्वर्यावृत्त्यर्थं शीघ्रमेव मनस्सङ्कल्पितकार्यसिद्ध्यर्थं स्वामिनः अनुग्रह प्रसादेन षट्चक्रमहासुदर्शन सह कुटुम्बानां क्षेम स्थैर्य धैर्य वीर्य विजय अभय आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काम्यमोक्ष चतुर्विध पुरुषार्थ फल सिद्ध्यर्थं शीघ्रमेव मनस्सङ्कल्पित कार्याणां आनुकूल्यता सिद्ध्यर्थं लोककल्याणार्थं स्वामिनः षट्चक्र महासुदर्शन नारसिंह नवग्रह धन्वन्तरि स्वामिनः अन्यस्वरूप वेदमूर्ति श्री अभयांजनेय स्वामिनः अन्यसूक्त सहित विशेष मूलमंत्र होमं आचार्य मुखेन अहं कारयिष्ये यथाशक्ति पूर्णाहुति होमं करिष्ये। మనసులో ఉన్నటువంటి సంకల్పం जमान संपूर्ण आयुष्यावृत्त्यर्थं लोक कल्याणार्थं स्वामिनः यजमानस्य जनकुल गोत्रोद्भवस्य उत्तराषाढा नक्षत्रे मकर राशो जातायाः पवन कल्याण नामधेयस्य यजमानस्य शरीरेः संपूर्ण आयुष्याभिवृद्ध्यर्थं मनोवाञ्छा फलसिद्धिरस्तु नारसिंह परिपूर्ण अनुग्रह प्रसादसिद्ध्यर्थं स्वामिनः पूर्णाहुति होमं होष्ये। ओम
ओम सप्तते अग्ने समिधः सप्त दिक्वा सप्त विषय सप्त धाम प्रियाणि अहोत्रा सप्त भाषा यजन्ति सप्तयोनिरावृणस्व घृतेन स्वाहा मनसा प्रजापतये स्वाहा ओम प्रथान विद्वारणश्च भृतेन पूर्णमाहुतिर्जुहोमि मनसा प्रजापतये स्वाहा पूर्णाहुतिमुहूर्तस्मुहूर्तो अस्तु ओम तो देवा अवन्तनो यतो विचक्रमे दिव्या सप्तधामभिस्वाहा तथान विद्वानश्चभृतेन पूर्णमाहुतिर्जुहोमि मनसा प्रजापतये स्वाहा पूर्णाहुतिमुहूर्तस्मुहूर्तो अस्तु यस्मादेवते नित्यं सर्वयज्ञमुखं भवेत् इमार्तयोर्तुतिः आदित्यस्तोमो नमः तयायुषं देवानां तयायुषं तन्मे तयायुषं दीर्घायुष्याय बलाय सिताय साइन बोर्ड आपको पुरुषाय नमः यथादित्ये आदिकेन सकलानिवेदयामि नमो नारायण नमो भगवते वासुदेवाय आनियं समर्पयामि आमिने नमः सर्वोपचाराणि समर्पयामि बाबाय बाबाय पति చెప్పండి స్వస్తి స్వస్తి శ్రద్ధ శ్రద్ధ మేధ ప్రజ్ఞ యశః బుద్ధిం శ్రియం దేహి మే అవ్యవాహన దేహి మే అవ్యవాహన ఓం నమ ఇతి మనసులో ఉన్నది స్వామి नमस्ते गारहवत्याय नमस्ते दक्षिणाग्नये नमः आहवनीयाय नमः आण्डस्वयोपपाद्याय कर्मे ఒక 5 తర్వాత 5 రండమ్మా అందరికి తింటే చాలండి ఒక 5 తర్వాత ఇంకో 5 శ్రీకేశవాదేవ నమోస్తుతే ओम नमस्ते गारहवत्याय नमस्ते दक्षिणाग्नये नमः आहवनीयाय महावेद्ये नमो नमः आण्डद्वयोपपाद्याय कर्म ब्रह्मस्वरूपिणे विघ्नेशाच्युत गोविन्दमाधवानन्द केशव कृष्ण ऋषिकेश वासुदेव नमोऽस्तुते विघ्नपुरुष परिपूर्णानुग्रह प्रसाद सिद्धिरस्तु यजमानस्य मनोवाञ्छा बल सिद्धिरस्तु బయటకు వచ్చాక కొంచెం 5 మాకినమ్మా త్వరగా అయిపోయింది ఒక రౌండ్ తిరిగినమ్మా చాలు హోమాలకు దూరంగా తిరగండి స్తంభం బయటికి దిగిపోతుంది నువ్వు మామూలు కదా
ఇదంతా అయిపోయింది. అక్కడికి వెనకాల ఉంచాలంటే మీకు ఆశీర్వాదం చేస్తారండి అందరూ. అందరూ వెళ్ళి వెనకాల ఇంకా ఎన్ని లోపల ఓం యో వైతానాం బ్రహ్మణో వేద అమృతేనామృతాం పురీ తస్మై బ్రహ్మాజ ఆయుకీర్తిం ప్రజాదదుః ఆగదే ఏవైనం ప్రణయతే బ్రాహ్మణ ఆయుషేయవర్ధరేత్ బ్రాహ్మణో వై సర్వా దేవతాః సర్వాభిదేవైనం దేవతాభివృద్ధరతి యావతీర్వై దేవతాస్తాః సర్వా వేదవిధి బ్రాహ్మణే వసంతి తస్మాత్ బ్రాహ్మణేభ్యో వేదవిభ్యో దివే దివే నమస్కుర్యాత్ శ్రీరంగేర్తయే ఏతా ఏవ దేవతాః ప్రీణాతి హర్యాప్య అనంతరాయాయ సర్వస్తోమోదినార్థముత్తమః భవతి సర్వస్యాప్తి సర్వస్య దిత్యే సర్వమేవ తేనాప్నోతి సర్వం జయతి వృషశైలాధిప ఏవ దైవతం నః వృషభాద్రీశ్వర ఏవ దైవతం నః అనిశైలాధిప ఏవ దైవతం నః భగవాన్ వేంకట ఏవ దైవతం నః శ్రీ శ్రీనివాస పరదైవతం నః శ్రీ శ్రీనివాస పరమంధరం నః శ్రీ శ్రీనివాస కులదైవతం నః శ్రీ శ్రీనివాస పరమాగజర్ నః వక్రాబ్జే భాగ్యలక్ష్మీః కరదల కమలే సర్వదా జ్ఞానలక్ష్మీః దోర్దండే వీరలక్ష్మీః హృదయ సరసిజే భూతకారుణ్యలక్ష్మీః ఖడ్గాగ్రే శౌర్యలక్ష్మీః నిఖిల గుణగణాడంబరీ కీర్తిలక్ష్మీః సర్వాంగే సౌమ్యలక్ష్మీః వయతు విజయతాం సర్వసామ్రాజ్యలక్ష్మీః శ్రీర్వర్ధ్యశ్రమాయుష్యమారోగ్యమావేదాత్ శోభామానం అధీయతే ధాన్యం ధనం వశం బహుపుత్రలాభం శతసంవత్సరం దీర్ఘమాయు శ్రీమంగళాద్రిపాణకాల లక్ష్మీ నృసింహస్వామి పరిపూర్ణానుగ్రహ ప్రసాదేన యజమానస్య శీఘ్రమేవ మనస్సంకల్పిత కార్యసిద్ధిరస్తు ఉన్నతోన్నతాభివృద్ధిరస్తు స్వామినః అనుగ్రహ ప్రసాదేన మనోవాంఛ ఫలసిద్ధిరస్తు నారసింహ సత్యక్రమః సుదర్శన నారసింహ ధన్వంతరీ హోమ పరిపూర్ణానుగ్రహ ప్రసాదేన యజమానస్య జనకుల గోత్రోద్భవస్య ఉత్తరాషాఢ నక్షత్ర మకర రాశో జాతాయాః పవన కళ్యాణ నామదేస్య యజమానస్య శరీరే సంపూర్ణ ఆయురారోగ్య ఐశ్వర్యాభివృద్ధిరస్తు ఆయుష్యాభివృద్ధిరస్తు గారు అట్లా Dubai is గుళ్ళోకి వెళ్ళొచ్చండి. గుళ్ళోకి వెళ్దామండి.
ఆహోష్టామయోగస్థానభూతేలు ఆదనాం ప్రేరణాయ చక్షసే ఓమస్మృతమోదసత్యస్య భాగే స్మారంగమామవోయ శిక్షయా ఇదన్యత ఆపోజనయథాయనో పునః గోవింద గోవింద ప్రాజెక్ట్ వారికి చూడండి ప్రతి ప్రాజెక్ట్ వారు మీరు చూడండి. ఒక్కసారి ధర్మకర్తలు వస్తుంది ఇవ్వండి. ఓకే మంగళాతి లక్ష్మీనాథి సార్ రెడీ అండి ఒక్క గత 6-7 ఏళ్లుగా అప్పుడప్పుడు ఆరోగ్య సమస్యలతో బాధపడుతున్నారు. ఆయనకి బ్యాక్ పెయిన్ తరచూ వస్తుంటుంది. అదేవిధంగా చిన్ననాటి నుంచి ఆయనకి బ్రాంకైటిస్ ఉంది. దానివల్ల శ్వాస సంబంధమైన ఇబ్బందులు కూడా పడుతుంటారు. విపరీతమైన పని ఒత్తిడి ఉన్నప్పటికీ ఆరోగ్యాన్ని సైతం లెక్క చేయకుండా ప్రజా సంక్షేమం, రాష్ట్ర అభివృద్ధి కోసం ఆయన నిద్రాహారాలు మాని కష్టపడుతున్న సంగతి మనందరికీ తెలిసిన విషయమే. ఈ నేపథ్యంలో ఆయన 4 రోజుల క్రితం సడన్ గా కార్యాలయంలో అధికారులతో మాట్లాడుతుండగా అస్వస్థతకు గురయ్యారు. కొద్ది రోజుల ముందే ఆయన అనీజీగా ఉండటం మేమందరం గమనించాము. ఎప్పటికప్పుడు ఏదో ఒక వైద్యం చేసుకుంటూ ఆయన అధికారిక కార్యక్రమాల్లో పాల్గొంటూనే ఉన్నారు. అయితే సడన్ గా సిక్ అయిన తర్వాత డాక్టర్లు, వ్యక్తిగత డాక్టర్లు మీరు అర్జెంట్ గా ఆసుపత్రికి వెళ్లి టెస్ట్లు అయి చేయించుకోవాల్సిన అవసరం ఉంది, మీ ఆరోగ్య పరిస్థితి బాగోలేదని చెప్పినప్పుడు ఆయన పుటాహుట్న ఆసుపత్రికి తీసుకెళ్లి అక్కడ పరీక్షలన్నీ చేసిన తర్వాత ఆయనకి ఆ రోజు సాయంత్రమే ఆపరేషన్ జరిగిన సంగతి మీ అందరికీ తెలిసింది. ఈ ఆయన ఆరోగ్య పరిస్థితి తెలుసుకున్న ప్రజలు చాలా ఆందోళనకు గురయ్యారు, బాధకు గురయ్యారు. ముఖ్యంగా జనసేన నాయకులు, వీర మహిళలు, జన సైనికుల పరిస్థితి అయితే చెప్పనవలసిన పని లేదు. ఈ 3 రోజులుగా రాష్ట్ర వ్యాప్తంగా అన్ని దేవాలయాల్లోనూ విశేషంగా పూజలు చేస్తున్నారు. ఆయన బాగా కోలుకోవాలని, సంపూర్ణ ఆరోగ్యవంతులుగా కావాలని కోరుకుంటూ అనేక దేవాలయాల్లో పూజలు నిర్వహిస్తున్నారు. అందులో భాగంగా ఈ రోజున మన మంగళగిరి నృసింహస్వామి క్షేత్రంలో, దివ్యక్షేత్రం మనకు తెలిసిందే, ఇక్కడ ఏ కోరికలు కోరుకున్నా తక్షణం ఆ భగవంతుడు నెరవేర్చడనని మనం గట్టి విశ్వాసంతో ఉంటాం. దీనిని పురస్కరించుకొని మన జనసేన నాయకులు గంజి చిరంజీవి గారి దంపతులు ఈ రోజున మహాసుదర్శన యాగాన్ని ఈ ఆలయ ప్రాంగణంలో నిర్వహించి పవన్ కళ్యాణ్ గారు సంపూర్ణ ఆరోగ్యాలతో మళ్ళీ ప్రజాసేవకు పునరంకితం కావాలని కోరుకుంటూ ఈ రోజున యజ్ఞం తలపెట్టారు. ఈ యజ్ఞం పూర్ణాహుతి ఇప్పుడే ముగిసింది. ఈ మన మంగళగిరి ఇన్ఛార్జి శ్రీనివాస్ గారు హైదరాబాద్ లో ఉండటం వల్ల ఇప్పుడే ఇక్కడి నుంచి బయలుదేరి వెళ్ళారు. అందుకని ఈ సందర్భంలో ఆయన హాజరు కాలేకపోయారు. ఈ యజ్ఞం హాజరై వెళ్ళారు. ఇప్పుడు ఈ సందర్భంలో, ఈ పూర్ణాహుతి సందర్భంలో ఆయన ఇక్కడ వెళ్ళలేకపోయారు. యజ్ఞ కాలం సాధారణంగా
అశేష తెలుగు ప్రజల అభిమాన నాయకుడు, ఈ రాష్ట్ర ఉప ముఖ్యమంత్రి, జనసేన అధ్యక్షులు శ్రీ పవన్ కళ్యాణ్ గారు కొద్ది రోజుల కిందట అనారోగ్యానికి గురై శస్త్రచికిత్స చేయించుకున్న సంగతి తెలిసిందే. ఆయన సంపూర్ణ ఆరోగ్యాన్ని కాంక్షిస్తూ ఈ రోజున రాష్ట్ర వ్యాప్తంగా ఆలయాల్లో పూజలు, యాగాలు, యజ్ఞాలు జరుగుతున్నాయి. అదేవిధంగా మన మంగళగిరిలో కూడా ఈ నరసింహస్వామి క్షేత్రంలో ఈ రోజున మహాసుదర్శన యాగాన్ని జనసేన నాయకులు శ్రీ చిరంజీవి గారి దంపతులు నిర్వహించారు. ఈ క్రతువులో నేను సైతం పాల్గొనడం చాలా సంతోషదాయకం. పవన్ కళ్యాణ్ గారు కోలుకుంటున్నారు. ఆయన ఆరోగ్యాన్ని కూడా పక్కకు పెట్టి ఈ మధ్యకాలంలో ఎక్కువగా పనిచేయటం వల్ల సమయానికి ఆహారం తీసుకోకపోవడం, సమయానికి విశ్రాంతి తీసుకోకపోవడం, నిద్రపోకపోవడం, ఇటువంటి కారణాల వల్ల చాలా ఆరోగ్యకరంగా ఇబ్బందులు ఎదుర్కొంటున్నారు. ఈ శస్త్రచికిత్సతో ఆయన కొంత కోలుకుంటారు. డాక్టర్లు విశ్రాంతి ఎక్కువ అవసరమని కూడా చెప్పారు, జాగ్రత్తలు తీసుకోవాలని చెప్పారు. డస్ట్కి, స్మోక్ అటువంటి వాటికి ఎక్స్పోజ్ కాకూడదని చెప్పారు. ఈ యజ్ఞం ఆయన ఆరోగ్యాన్ని మెరుగుపరుస్తుందని భావిస్తూ ఆ నరసింహస్వామి కృప ఆయనకి ఎల్లప్పుడూ ఉండాలని మనసారా కోరుకుంటున్నాం. ప్లీజ్